मङ्गलाचरणं कुर्मः। ॐ। यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणा सेव्यतामक्षयो धीराः सश्रिये चामृताय च। आम्। मान्यः, अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य तत्र प्रथमकाण्डस्य स्वर्गवर्गस्य तत्र श्लोकान् पठन्तः स्मः। अस्माकं क्रमे त्रिंशः पाठः गतपाठः प्रवृत्तः। तत्र शम्भोः 48 कानिचन नामानि पठितानि। भूतेशः, खण्डपरशुर्गिरिशो, गिरीशो मृडः, मृत्युञ्जयः, कृत्तिवासाः, पिनाकी, प्रमथाधिपः इति। इदानीं तावत् अस्माकं क्रमे 31 पाठस्य आरम्भः भवति। तत्र अग्रिमः श्लोकः इदानीं पठ्यते। क्षणमेकम्। आम्, एषः श्लोकः अस्ति 32 श्लोकः। आम्। फलकं दृश्यते खलु मान्यः? आं महोदय, दृश्यते। अस्तु। तत्र उग्रः उग्रः कपर्दी श्रीकण्ठः शितिकण्ठः कपालभृत् वामदेवो महादेवो विरूपाक्षस्त्रिलोचनः इति श्लोकं पुरस्कृत्य अद्य वयं विचारं करिष्यामः। पश्यामः कथं कथं व्याख्याता तत्र व्याख्याति। आम्, उग्रः अस्मिन् विषये अत्र पश्यन्तु। उच्यति अर्थात् क्रुधा संबध्यते। क्रुध धकारान्तः शब्दः कोपार्थे क्रोधार्थे, नाम क्रोधेन संबध्यते यः सः उग्रः। अत्र एवं व्युत्पत्तौ उच् समवाये इति धातुः भवति। अस्य अस्मात् धातोः रन् इति प्रत्ययः भवति। ऋज्रेन्द्र इत्यादि एकं सुदीर्घम् उणादिसूत्रं, तेन रन् प्रत्ययः भवति। गश्चान्तादेशः अर्थात् धातोः अन्त्यस्य वर्णस्य स्थाने गकारादेशः च भवति। अतः का स्थितिः जायते? उच् रन्, उच् र, चकारस्य स्थाने गकारादेशः, उग् र मेलनेन उग्र इति प्रयोगः सिद्धः भवति। विभक्तिकार्ये उग्रः इति रूपं प्राप्नुमः। इति एकम्। ततः अपरं नाम पश्यामः, कपर्दी इति। तत्र कथयति पश्यन्तु। कपर्दः अस्य अस्ति, कपर्दः अस्य अस्ति इति अर्थे तत्र अस्ति खलु अत इनिठनौ इत्यनेन सूत्रेण इनि प्रत्ययः भवति। कस्मात्?
कपर्द इति शब्दात्। तर्हि कपर्द इनि इनि एतस्य इन् अवशिष्यते। कपर्द इन् यस्य इति चैतन्येन दकारोत्तरवर्तिनः लकारस्य लोपः। कपर्दिन्। ततः स्वामिन् एतस्य स्वामी स्वामिनौ स्वामिनः इत्यादि निरूपाणि यथा तद्वत् कपर्दिन् एतस्य कपर्दी कपर्दिनौ कपर्दिनः इमानि रूपाणि भवन्ति। कपर्द शब्दः तु तत्र शिवस्य जटार्थे प्रयुज्यते। अग्रे आगमिष्यति। तत्र पर्वपूर्ण इति धातोः भावे क्विप् प्रत्ययं कृत्वा वकारस्य लोपं कृत्वा पर् इति शब्दः साध्यते। ततः केन पूर्तिं ददाति इति कपर्दः कप् प्रत्ययान्तः शब्दः साधयिष्यते अग्रे। अतः कपर्द शब्दविषये विस्तरेण तदा एव चर्चां करिष्यामः यदा सः शब्दः मूले आगमिष्यति। अधुना सामान्यार्थः कपर्द शब्दस्य शिवजटा इति बुद्धौ स्थापनीयः। तर्हि शिवजटा इति अर्थः कपर्द शब्दस्य भवति। तादृशः कपर्दः अस्य अस्ति इति कारणात् एषः कपर्दी भवति इति। सम्यक्। ततः अग्रिमं शब्दं पश्यन्तु। श्रीकण्ठः इति। तद्विषये किं कथयति पश्यन्तु। श्रीः कण्ठे यस्य। तर्हि श्री एतस्य कोऽर्थः अत्र स्वीकृतः शोभा। शोभा नाम दीप्तिः। हम्म। तर्हि श्रीः यस्य कण्ठे भवति सः श्रीकण्ठः भवति। बहुव्रीहिसमासः अस्ति। बहुव्रीहौ यद्यपि सप्तम्यन्तस्य पूर्वनिपातः भवति कण्ठे कालः इत्यादिषु यथा, परन्तु क्वचित् परतः अपि सप्तम्यन्तं निपात्यते। गड्वादिभ्यः परा सप्तमी वाच्या इत्यपि अस्ति बहुव्रीहौ। एवं हाँ, तत्र कण्ठ शब्दः तु शरीरावयववाचकः। शरीरावयववाचकः तद्विषये तु अग्रे चर्चा करिष्यते। कठि इति धातोः अच् प्रत्ययान्तः सः शब्दः साधयिष्यते। मूले यदा आगमिष्यति कण्ठशब्दः तदा तत्रैव तस्य व्युत्पत्तिं सूक्ष्मतया विचारयिष्यामः। आ, ततः शितिः शितिकण्ठः इति अस्ति खलु अग्रिमं नाम। तत्र उच्यते शितिः कण्ठः अस्य। अत्रापि विग्रहः तत्र बहुव्रीहिपरतया एव क्रियते। शितिः एतस्य अपि बहवः अर्थाः दृश्यन्ते। शितिः एतस्य कृष्णः इत्यपि अर्थः अस्ति। कृष्णः नाम कृष्णवर्णविशेषः। अत्र तु कालः इत्यपि अर्थः स्वीकृतः अस्ति। एवं बहवः अर्थाः स्वीकृताः वर्तन्ते। नाम कालः अस्य कण्ठः वर्तते, अतः एषः शितिकण्ठः अस्ति। अथवा विषपानादिकारणेन विषपानजन्य कृष्णता ब्लैकनेस तस्य कण्ठे दृश्यते इति कारणतः अपि सः शितिकण्ठः भवितुमर्हति यदि शिति इति शब्दस्य कृष्णार्थः स्वीक्रियते तर्हि। सम्यक्। अग्रे अस्ति हा
हा, एषः श्लोकः तु जातः अग्रे। अग्रे किमस्ति कपालभृत् इति पश्यन्तु। एतस्य कथं व्युत्पत्तिः। कपालं बिभर्ति इति कपालभृत्। कपालमिति कर्मण्युपपदे डुभ्रिय इति धातु भृङ् धातुः भरणार्थकः। अ, तादृशे अर्थे एषः धातुः स्वीक्रियते। अतः कपाल इति उपपदे सति भृ धातोः क्विप् प्रत्ययः भवति। क्विप् च इत्यादीनि अनुशासनानि सन्ति एव। अतः कपाल भृ क्विप्, क्विपः सर्वलोपः भवति। ततः ह्रस्वस्य पितिकृति तुक् इत्यनेन तुगागमः भवति। स च कित्वात् भृ इति धातोः अन्तावयवः भवति। अतः कपालभृत् तकारस्य दकारः जष्टुं विकल्पेन भवति। यथा रामात् रामाद् इति भवति तद्वत् कपालभृत् कपालभृद् इति रूपद्वयं तत्र सिद्ध्यति। तर्हि कपालः नाम इत्यनेन अत्र किं गृह्यते इति चेत् भिक्षापात्रं। कल्पद्रुमं वयं पश्यामश्चेत् कपालम् अर्थात् भिक्षापात्रं बिभर्ति नाम धारयति धरति। अयमपि अर्थः अस्य धातोः भवति तत्र कल्पद्रुमे दृश्यते। भिक्षापात्रं यः स्वीकृत्य तिष्ठति सर्वदा भिक्षाश्रितः भवति भिक्षां याचते तादृशः शिवः अस्माकं कपालभृत् भवति। कपाल एतस्य शब्दस्य मस्तकम् इत्यपि एकः अर्थः भवति। तथा चेत् नराणाम् अथवा दैत्यानां मुण्डमालविशेषं मुण्डमालाविशेषं धरति बिभर्ति। यदि भृधातो धारणार्थः स्वीकरणीयः तथापि सः कपालभृत् भवितुम् अर्हति। एवं खलु। यतः पुराणेषु तादृशमपि रूपं प्रचण्डरूपं चण्डरूपं श्रूयते शिवस्य यदा सः दुष्टसंहाररतः भवति तदा। हम्म? हम्म। अग्रे अस्ति वामदेवो महादेवो विरूपाक्षस्त्रिलोचनः। वामदेवः इत्यनेन किं विवक्षितम् तत्पश्यन्तु। वामयति अर्थात् वमनं कारयति। वॉमिटिंग भवति खलु तत् कारयति परन्तु केषां दुष्टानां कारयति। ये दुष्टाः भवन्ति सज्जनान् पीडयन्ति नक्तं दिवम् अधर्ममार्गेण एव अन्येषां बाधां जनयन्ति तेषां मदं वामयति। अतः कारणात् एषः वामः अस्ति। कः शिवः। कथं सिद्ध्यति वामशब्दः अत्र वम् उद्गीरणे इति धातुः भवति। पित् एषः धातुः टुवम् अस्मात् णिच् भवति वम् टु एतस्य तु इति संज्ञा भवति आदरीं टुडवः लोपः च भवति। ततः वम् णिच् उपधा वृद्धिः वाम इ वामी नन्दिग्रहि पचादिभ्यो ल्युणिन्यचः इत्यनेन अच् प्रत्ययः वामी अ णेर् इत्यनेन णेः लोपः वाम अ वाम इति सिद्धं भवति। ततः कर्मधारयः भवति। वामश्चासौ देवश्च वामदेवः इति। हम्म? एवमस्ति। अन्याः अपि बहुविधाः व्युत्पत्तयः अत्र प्रदत्ताः वर्तन्ते। प्रसिद्धा या व्युत्पत्तिः अस्ति तां व्याख्याता आदौ ददाति।
तथापि तावदपि ज्ञातं चेत् पर्याप्तम्। तर्हि वामश्चासौ देवश्च वामदेवः इति कर्मधारय समासः भवति। कर्मधारय तत्पुरुषसमासः भवति। वामदेवः महादेवः इत्यस्ति खलु अग्रे। तदनन्तरं विरूपाक्षः, तदनन्तरं त्रिलोचनः। महादेवः इत्यत्र पश्यन्तु। महाश्चासौ देवश्च। अपि च देव तु देवशब्दः तु दिवुक्रीडादिधातोः तत्र अच् प्रत्ययान्तः सिद्ध्यत्येव। महाश्चासौ देवश्च, तत्र महत् देव यदा समासं वयं कुर्मः, महत् देव, महत् शब्दः च मह धातोः, महि पूजायाम् इति धातुः अस्ति, तस्मात् औणादिके अतिप्रत्यये कृते महत् शब्दः सिद्धः भवति। सः त्रिलिङ्गी। महान् महान्तो महान्तः इति पुल्लिङ्गे, महती महत्यौ महत्यः इति स्त्रीलिङ्गे, महत् महती महान्ती इति नपुंसकलिङ्गे च भवन्ति। तर्हि महत् महाश्चासौ देवश्च महादेवः। महत् देव इति स्थिते तकारस्य आत्वं भवति। आन् महतः समानाधिकरणजातीययोः इत्यनेन सवर्णदीर्घः च जायते, महादेवः इति प्रयोगः सिद्धः भवति। महोदय, आम्। नमस्ते। अत्र महाश्चासौ तत्र अनुस्वारः कथम्? एतदस्ति, पदान्ते नकारः। न न, एतद् अस्ति खलु किम्, अत्रानुनासिकात् परोऽनुस्वारः। तत्तु पदान्ते न भवति न। न न तत् नश्य विप्रशान् वा? आम्, तदनन्तरं महान् चासौ इति भवति, तदनन्तरं न स्थाने रु भवति, महारु चासौ। नश्य विप्रशान्। हा। न तद् हनुमांश्च। अस्तु। धन्यवादः। अत्र तदेव। अत्र अनुनासिक। सत्यम्। अम्परे छवि च इत्यत्र अम्परः छवकः अस्ति, च अस्ति, अतः नकारस्य रुत्वं भवति। हाँ। रुत्वस्य रेफस्य रु एतस्य र अवशिष्यते, र एतस्य स्थाने विसर्गः भवति, तस्य विसर्जनीयस्य साहित्येन सत्वं भवति, सकारस्य शकारः श आगच्छति। हाँ। तर्हि तत्र एकः अवगतम्। हा, अहमपि स्मरन् अस्मि। तत्र नियमद्वयम् अस्ति। एकं तु अत्रानुनासिकः पूर्वस्य तु वा, नाम अत्र रुप्रकरणे हम्म। रोः पूर्वस्य अनुनासिकः भवति, अतः अत्र अनुनासिकः अपि शुद्धः महा हम्म। भवति खलु, चन्द्राकृति। चन्द्रबिन्दु। सः अपि शुद्धः। अपि च वा इत्युक्तम्, अत्र अनुनासिकः पूर्वस्य तु वा, तर्हि यस्मिन् पक्षे अनुनासिकः न भवति तस्मिन् पक्षे अनुस्वारागमः भवति। अतः अनुस्वारस्य क्षन्तव्य किमुक्तं तद्, अनुनासिकात् परोऽनुस्वारः इत्यनेन अनुस्वारः अवगन्तव्यः। एषा प्रक्रिया अस्ति। तत् अस्ति खलु, नश्चव्यप्रशान् इत्यादि उदाहरणानि उच्यन्ते खलु, आम् महोदय। चक्रींस्त्रायस्व इत्यादीनि तानि तद्वत्। अस्तु। अग्रे अस्ति विरूपाक्षः इति अस्ति खलु, सत्यं विरूपाक्षः त्रिलोचनः। तत्र कथयति विविधानि वि विविधार्थे वि इति शब्दः प्रयुक्तः अस्ति। कुत्र? विरूपाक्षशब्दे। विविधानि नाम अनेकप्रकारकाणि, रविचन्द्राग्निरूपाणि, हाँ? अक्षीणि यस्य, नाम अनेकप्रकारकाणि, अनेकप्रकारकरूपाणि, अक्षीणि अर्थात् नेत्राणि वर्तन्ते तस्य। तस्य एकं नेत्रमस्ति रविः, अपरं नेत्रमस्ति चन्द्रः, अग्निः, एवं रीत्या तस्य बहूनि नेत्राणि वर्तन्ते। आकाशे देदीप्यमानं प्रत्येकं नक्षत्रं तस्य महादेवस्य नक्षत्रम् अस्ति। महादेवः कः? सर्वव्यापकः, सर्वेषु
आकारेषु विद्यमानः सः निराकारः परमेश्वरः ईश्वरः महादेवः। सम्यक्। हाँ, शिवस्य पुराणेषु उक्तः यः शिवः पार्वतीपतिः, तस्य जटा अस्ति, गङ्गा अस्ति, हाँ, कण्ठे सर्पः अस्ति, इत्यादि इत्यादि। तत्र सिम्बालिक् मीनिङ्ग्स् भवितुम् अर्हन्ति, परन्तु वेदे शिवः नाम सर्वव्यापकः, सर्वव्यापकं परब्रह्म, हाँ, यः वर्तते, तदेव सर्वेषु आकारेषु आकाररहितः सन् सः विद्यमानः इति यजुर्वेदः एव कथयति। ॐ खं ब्रह्म इति, नाम ख मीन्स् आकाश, आकाशवत् यः सर्वत्र व्यापकः सः शिवः, यस्य कृते पुराणे एकम् अत्यन्तं रुचिकरं रूपं दत्तं वर्तते। पार्वतीपतिः, अनादिः, अनन्तः, अ, दुष्टनाशकः, सज्जनरक्षकः इत्यादिकम्। अथ तस्य सर्वव्यापकस्य शिवस्य रविः, चन्द्रः, अग्निः इत्यादीनि रूपाणि भवन्ति इति, इत्यादीनि नेत्राणि भवन्ति, अतः सः विरूपाक्षः अस्ति। तर्हि अत्र बहुव्रीहि समासः भवति। केषां बहुव्रीहि समासः अस्ति? वि रूप अक्षि। रूप अक्षि इत्यत्र सवर्णदीर्घः क्रियते। विरूपाक्षि, अक्षि इत्यत्र ह्रस्व इकारान्तः शब्दः भवति, विरूपाक्षि। तर्हि विरूपाक्षि इति ह्रस्वान्तात् इकारान्तात् बहुव्रीहेः समासान्तः षच् प्रत्ययः भवति, तदर्थम् अत्र सूत्रमेव स्मारितवान् अस्ति। बहुव्रीहौ सख्यक्षणोः स्वाङ्गात् षच्। बहुव्रीहि समासे सक्थि अक्षणी इति यदि अन्ते भवति, क्षन्तव्यः, सक्थि अक्षि इति शब्दः यदि बहुव्रीहि समासस्य अन्ते भवति, तदा तस्मात् षच् इति प्रत्ययः भवति, शचः अवशिष्यते। अतः का स्थितिः जायते? विरूपाक्षि अ, यस्य इति चैतन्येन क्षि इत्यत्र विद्यमानः इकारः लुप्यते। विरूपाक्ष अ, विरूपाक्ष, विरूपाक्ष विभक्तिकार्ये कृते विरूपाक्षः इति प्रयोगः सिद्धः भवति। एवमत्र विवेकः करणीयः। अन्याः अपि अत्र व्युत्पत्तयः उक्ताः वर्तन्ते, परन्तु तासां प्रसिद्धा व्युत्पत्तिः अत्र अस्माभिः विचारिता तावदेव। त्रिलोचनः इत्यपि प्रसिद्धं नाम शिवस्य भवति। त्रीणि लोचनानि यस्य, पुराणे पुराणोक्तशिवे वयं त्रीणि लोचनानि पश्यामः खलु। सामान्यतया नेत्रद्वयं तु यथा अस्माकं वर्तते तथा तु अस्ति एव, मस्तके एकं तृतीयम् इतोपि भवति। प्रलयकाले एव तस्य उद्घाटनं भवति, यदा सः शिवः संहारं करोति। अपि च एते पृथक् न सन्ति। कथादृष्ट्या कदाचित् अलङ्कारदृष्ट्या उच्यते, आं विष्णुः ब्रह्मा विष्णुः महेशः, तथा न। एकस्याः एव शक्तेः इमानि नामान्तराणि वर्तन्ते। सः एव शिवः वर्तते, सः एव विष्णुः वर्तते, सः एव ब्रह्मा वर्तते। यतः वेदः एकेश्वरवादस्य पोषकः, प्रतिपादकः च। ईश्वरः अनेकः कदापि न भवति, एकः एव भवति। आम्, अनेकेषु पदार्थेषु सः एकः विद्यमानः भवति, तत्तु अस्ति। तर्हि त्रीणि लोचनानि भवन्ति यस्य, सः त्रिलोचनः भवति। अत्रापि बहुव्रीहिः आश्रितः दृश्यते। त्रिषु कालेषु लोकेषु, नाम त्रिषु कालेषु अथवा त्रिषु लोकेषु अथवा त्रिषु गुणेषु, सत्त्वरजस्तमांसि त्रयः लोकाः, भूभुवः स्वः इत्यादयः लोकाः। आ, वेदेषु त्रयः वेदाः, वेदत्रयी इति यद् अस्ति, सामवेद यजुर्,
लोचनं नाम लोचनं शब्दः ज्ञानार्थे अपि अस्ति। ज्ञानं नाम बोधः अस्ति यस्य सः अपि त्रिलोचनः भवितुम् अर्हति। त्रयः वेदाः वर्णाः अकारोकारमकाराः अत्र पश्यन्तु, वेदशब्दः वर्णार्थे अपि अस्ति मान्यः। हम्म? अत्र अवधानं कुर्वन्तु। त्रयः वेदाः, वेदः वर्णार्थे ते के, एकः अकारः, अपरः उकारः, तृतीयः मकारः। अ ओ इति मेलनेन किञ्चित् दर्शयामि। अ ओ अत्र या व्युत्पत्तिः एवं ग्रन्थकारेण उच्यमाना अस्ति, तत्र के त्रयः वर्णाः उक्ताः? क्षन्तव्यम्, अ, तदनन्तरम् अग्रे किमुक्तं तत्र? अकार ओकार, उकार। हाँ, ओकार उकारः अस्ति। हाँ, ओकार न उकार उकार। उकार हाँ, हा, उकार अकार ओकार इति उक्तं, परन्तु मकार मकार मकार। सम्यक्। अत्र यदि गुणं कुर्मः तर्हि किं जातम्? ओम। ओ ओ एवं। सम्यक्। म, पश्यन्तु, एतदपि ईश्वरस्य नाम। वस्तुतः एतद् अपि इति न, एतदेव वेदे सङ्कीर्तितं नाम अस्ति। ईश्वरस्य वैदिकं नाम किम्? ॐ। पश्यन्तु, यजुर्वेदस्य अन्तिमः मन्त्रः कथयति, योऽसावादित्ये पुरुषः सोऽसावहम् ॐ खं ब्रह्म। अपि च आरम्भार्थे अभ्यादानार्थे महर्षि पाणिनिः अत्र प्लुतं सूचयति एवम्। ॐ तत्किञ्चिदहं दर्शयामि। प्रसङ्गः आरब्धः अस्ति, अतः किञ्चित् वदामि। सूत्रमस्ति, ओमभ्यादाने 8 to 87। अत्र पश्यन्तु, अभ्यादानं प्रारम्भः नाम यदा वयं किमपि प्रारम्भं कर्तुम् इच्छामः, तदा अस्माकं वैदिककालतः आरभ्य परम्परा अस्ति यत् एषः ओम् इति प्लुतः करणीयः। सम्यक्। अधुनैव भानुजी दीक्षित महोदय उक्तवान् खलु यत् अ उ म एते त्रयः वर्णाः वर्तन्ते यस्य, सः अपि त्रिलोचनः भवति। हा? अथ पाणिनिः महोदय तत्र अभ्यादानार्थे नाम प्लुतमपि कथयति। अतः तत्र मम सन्देशेषु अथवा अन्यत्र अन्यत्र भवद्भिः उक्तं स्यात्, दृष्टमपि स्यात् कदाचित्, अहं तत्र एवं प्लुतं लिखामि, यतः ऋषिणा तथा उक्तम् अस्ति। सम्यक्। अतः तत्र या व्युत्पत्ति उच्यमाना अस्ति नाम त्रयः वेदाः वर्णाकारमकाराः वा लोचनानि वर्तन्ते यस्य, तर्हि ओम् इति लेखने अथवा इति कथने अपि शिवस्य विशिष्टः अर्थः भवति। अपि च अत्र इतोपि अन्तः यदा प्रविशामः अ उम एतेषामपि अर्थाः भवन्ति। अवरक्षणे इति धातोः औणादिके मन् प्रत्यये कृते ओम् इति शब्दः सिद्धः भवति। हम्म। अतः एवम् ईश्वरस्य, अपि च योगदर्शनकारः अपि कथयति किं, तस्य वाचकः प्रणवः, नाम ईश्वरस्य वाचकः एषः प्रणवः। प्रणवः नाम ॐ, ईश्वरस्य आद्यं नाम भवति यद्वेदे सङ्कीर्तितं भवति। ॐ तत्रापि भवन्तः मङ्गलरूपेण यदि आरम्भं कर्तुम् इच्छन्ति तर्हि ॐ इति लिख्यते। एतदेव पुरस्कृत्य आ, महर्षिणा स्वामी दयानंद सरस्वती वर्येण मुख्यतया एषः ध्वनिः कृतः यत् भोः वेदे अष्टाध्याय्यां कोशेषु तत्र तत्र त्रिगुणात्मकस्य तस्य ईश्वरस्य सर्वाधिकतया सार्थकं किञ्चन नाम अस्ति यदि, तत् ओम् इति भवति। अस्तु, यद्यपि ओम् एतस्य मुख्या चर्चा अत्र नास्ति, तथापि ओम् इति अर्थः त्रिलोचनशब्दादपि आयाति इति अत्र व्याख्यात्रा तत्र प्रस्तुतं प्रतिपादितं मान्यः। एवम् अत्र एषः श्लोकः भवति। अद्यतनपाठम् आदाय भवतां कश्चन प्रश्नः अस्ति चेत् उपस्थापनीयः मान्यः। महोदय नमस्ते। नमस्ते। महोदय
प्रथमं शब्दम् आश्रित्य महोदय तत्र उग्र इति शब्दे महोदय व्याख्याने एका पङ्क्ति दत्ता महोदय। हम्म। अत्र पश्यतु महोदय, उग्रक्षत्रियतः शूद्र्यां सुनावुत्कट रुद्र्यो उग्र वचा विचिक्किकयोः विचिक्किकयोः, हाँ। महोदय। उग्रः क्षत्रियतः अत्र तसिल् तस् प्रत्ययः सप्तम्यर्थे अस्ति। सार्वविभक्तिकस्तसिः इति उच्यते एषः। वयं तु सद्यः एतावता अस्माभिः पञ्चम्यर्थे तसिः अस्ति इति श्रुतवन्तः स्याम। गृहतः गच्छति नाम गृहात् गच्छति इति न। यत् अन्यत्र पश्यतु सर्वत्र सप्तमी अस्ति। शूद्र्यां सप्तमी अस्ति, सूनौ सप्तमी अस्ति, उत्कटरुद्रयोः सप्तमी अस्ति, वचा विच्छिक्किकयोः इत्यपि सप्तमी अस्ति। किन्तु क्षत्रियतः इत्यत्र तः इत्यस्य अर्थः अस्ति क्षत्रियतः, एतस्य अर्थः अस्ति क्षत्रिये इति। नाम उग्रः इति शब्दः क्षत्रियार्थे अपि प्रयुज्यन्ते, क्षत्रियाः अपि उग्राः भवन्ति इति भावः। शूद्र्यार्थे अपि प्रयुज्यते, शूद्री काचित् तस्याः अर्थे अपि स्यात्। तत् किमर्थम् एतदुक्तं, कस्य कोशस्य इदमुदाहरणम् इत्यपि द्रष्टव्यम्। नाम एते किमपि नास्ति, अस्मिन् श्लोके उग्रशब्दस्य पर्यायशब्दाः उक्ताः वर्तन्ते तावदेव। अथवा एतेषु एतेषु अर्थेषु उग्रशब्दः प्रयुज्यते इत्येव। क्षत्रियः सर्वदा उग्रः भवति, यदि सः उग्रः एव न भवति तर्हि युद्धं कथं कुर्यात्, अतः एवम् उक्तम्। अस्तु शूद्री किमर्थम् उग्रा भवति तत्तु द्रष्टव्यम्। तस्याः कर्म तथा भवति अतः वा इति। अस्तु। अस्तु महोदय, अग्रे अग्रे अस्ति महोदय श्रीकण्ठ। श्रीकण्ठः कुरु जाङ्गले शङ्करे च महोदय। अस्याः जाङ्गलार्थे अपि अस्ति कुरुजाङ्गले, नाम कुरोः जाङ्गलं, कुरुप्रदेशस्य जङ्गलक्षेत्रं यद् वर्तते, तादृशे अर्थे अपि एषः शब्दः प्रयुज्यते इत्यर्थः। जङ्गलशब्दः संस्कृते अपि अस्ति, तत्र कस्य निर्जनस्थान अर्थे जङ्गलशब्दः प्रयुक्तः अस्ति, कल्पद्रुमे द्रष्टुं शक्यते। नाम कुरोः जाङ्गलम, जंगले भवन जाङ्गलम, कुरु के जंगलों में जो कुछ होता है उसके अर्थ में भी श्रीकंठ शब्द प्रयुक्त होता है। कोई होगी वस्तु द्रष्टव्यम्, अत्र इतोपि अनुसन्धानं करणीयम्। शङ्करे च, शङ्करार्थे तु वयं पठन्तः स्मः एव। पूर्वमपि महोदय महेश्वर इति प्रसङ्गः जातः महोदय, तत्रापि वयं चर्चां कृतवन्तः। महत् इति शब्द कश्चन उणादि अतिप्रत्ययं योजयित्वा आम् आम् आम्, सिद्ध्यति। साधितः महोदय। महोदय मया उणादि कोशः दृष्टः महोदय, तत्र न लब्धः महोदय अति इति तदेव कश्चन। एवं भवति। उणादीनां विषये तदेव उक्तं खलु मया गते पाठे, सः सिद्धान्तः बुद्धौ स्थापनीयः। न अत्र सर्वे प्रत्ययाः सर्वाः च प्रकृतयः कदाचित् नापि दृश्यन्ते, तथा भवति। तथा अस्तु एकवारं अस्तु। ट्रै कुर्मः। बहुलकात् महोदय हाँ हाँ, एकक्षणम्, एकवारं तथा अस्तु ट्रै अस्तु कुर्मः। महोदय। अस्ति खलु, अति अत्र अस्ति, पश्यतु। वर्तमाने पृषद् अत्र अस्ति खलु, महत् बृहन् महत्, महत् शब्दः अत्र अस्ति खलु निपातितः। अस्तु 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 महोदय, हाँ, क्षम्यताम्। अस्तु अति महोदय। प्रत्ययान्तः निपातितः, अतः तत्र अस्तु लभ्यते। अस्तु। अस्तु, अन्यत् अद्यतनपाठम् आदाय प्रश्नाः। समूहे ये प्रश्नाः भवता पृष्टाः तेषाम् उत्तरमहं समूहे एव दास्यामि यदा समयं प्राप्स्यामि। अद्यतनपाठमादाय कोऽपि प्रश्नः इतोपि अस्ति चेत् पृच्छन्तु। सम्यक्, तर्हि अस्तु, मङ्गलं कुर्मः। अग्रिमकक्षायाम् अग्रे पठिष्यामः। समूहस्थप्रश्नान् अहं यावत् शक्यम् अद्य वा श्वः वा तत्र समाधानं करिष्यामि। टैप् कर्तुं समयं लभे यदि टैप् कुर्याम्, अन्यथा वाय्स् मेसेज् प्रेषयिष्यामि। अस्तु महोदय, धन्यवादः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः स्येव्यतामक्षयो धीराः सर्षिये चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य एषः तत्र अस्माकं क्रमे 31 पाठः सम्पन्नतामगात्। अग्रिमे पाठे
अग्रिमं पद्यमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः।